विश्वरूपेभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो क्षत्रुभ्यश्च हेतृभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्ठेभ्यो निधावेभ्यश्च वो नमो ऋषिभ्यो धन्वकृभ्यश्च वो नमो मृगयुभ्यः शनिभ्यश्च वो नमो स्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेघष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमः उर्भल्याय च खल्याय च नमः श्रोत्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रमाय च प्रणविश्रमाय च नमः आशुषेणाय च सुरधाय च नमः शूराय चावभिन्नते च नमो धर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृदाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे च सुधिमते च नमः तीक्ष्णेधवेनाग्धे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पक्षाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भक्ष्याय च नमो वर्ष्याय च हर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुराय च